इदानीम् अहं लघ्वीं बालिकां शाम्भवीम् आह्वयामि यत् सा सङ्कटनाशनस्तोत्रेण अस्माकं मङ्गलाचरणं कुर्यात्। हेलो, नमो नमः। क्षमं महोदय कृपया यशसादेव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्या पठेन्नरः न च विद्याभयं तस्य सर्वसिद्धिकर प्रभो विद्यार्थी लभते विद्या धनार्थी लभते गतिम् यत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिम् मुह्येत गणपते स्तोत्रम् चतुर्मासे गमनं लभेत संवत्सरेण सिद्धिं च लभते न संशयः अष्टानां ब्राह्मणानां च लिखित्वा यत् समर्पयेत् तस्य विद्या भवेत् सर्वा सर्वेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनस्तोत्रं सम्पूर्णं श्रीगजाननार्पणमस्तु। शिवं भवतु शिवं भवतु शिवं भवतु। शिवं भवतु। श्रीगणेशाय नमः। बहु सम्यक् रूपेण शाम्भवी भवती मङ्गलाचरणं कृतवती। संस्कृतस्य कृते एव वयं कार्यक्रमं कुर्मः। अस्माकं मध्ये संस्कृतानुरागी संस्कृतज्ञः एकः प्रशिक्षकः यः सदैव अस्माकं मध्ये प्रशिक्षकरूपेण उपस्थितः भवति, सः अद्यतनीयस्य कार्यक्रमस्य सञ्चालकः अपि अस्ति। सः सूत्रधारः अस्ति, परन्तु अहं चिन्तयामि यत् तस्य मनोगतम् अपि वयं श्रोतुम् इच्छामः। अतः अहम् आह्वयामि मुकेश महोदयं यत् कृपया संस्कृतस्य विषये स्वमनोगतं प्रस्तुतं करोतु, तदनन्तरम् अग्रे सञ्चालनम् अपि करोतु। धन्यवादाः महोदयाः। एषः अवसरः मह्यं दत्तः, तस्य कृते अहं पुनः धन्यवादान् ज्ञापयामि। पुनः सर्वेभ्यः नमः। अद्य अहं संस्कृतस्य विषये किञ्चित् वक्तुम् इच्छामि। अहं तदेव वदिष्यामि यत् अहम् अनुभूतवान्, यत् किमपि अहं संस्कृतस्य विषये दृष्टवान्, यत् किमपि मया श्रुतं, तस्य विषये मनोगतम् अहम् इदानीं वदामि। मम चिन्तनमस्ति, सर्वे जानन्ति एव एतत्तु, सर्वेषु प्राणिषु मानवजीवनं बहु दुर्लभं भवति, बहु महत्त्वपूर्णं भवति। तस्य कारणम् अस्ति यत् यदि मानवः स्वबुद्धेः प्रयोगं करोति सम्यक्तया, चेत् सः ईश्वरमपि प्राप्तुं शक्नोति। ईश्वरस्य प्राप्तिः बुद्ध्या सह कर्तुं शक्नुयात्। अपि च वयं श्रुतवन्तः, अस्माकं मनीषिणः वदन्ति यत् ब्रह्मैव ब्रह्म भवति, ब्रह्मवित् ब्रह्मैव भवति। अर्थात यह ईश्वरं जानाति, यह ईश्वरं प्राप्नोति, सः ब्रह्म अर्थात ईश्वरः एव भवति। अर्थात यदि मनुष्यः प्रयत्नं करोति चेत् ईश्वर पदवीम् अपि प्राप्तुं शक्नोति इति वयं श्रुतवन्तः, इति वयं ज्ञातवन्तः। ईश्वरप्राप्त्यर्थं सन्ति बहवः मार्गाः। तेषु एकः बहु प्रचलितः बहुचर्चितः मार्गः यः अस्ति, सः अस्ति यत् यदि मनुष्यः अस्माकं शास्त्रेषु उक्तानां पुरुषार्थचतुष्टयानाम् अनुसरणं सम्यक्तया करोति चेत् निश्चयेन
सः ईश्वरं प्राप्तुं शक्नोति। अस्माकं मनीषिणः कथयन्ति यत् ब्रह्मविद् ब्रह्मैव भवति, अर्थात् यः ईश्वरं जानाति सः ईश्वरः एव भवितुमर्हति। तर्हि मनुष्ये एतावती शक्तिः अस्ति यत् यः सः प्रयत्नेन ईश्वरः भवितुम् अर्हति। अहम् उक्तवान् आसम् यत् तस्य सन्ति बहवः मार्गाः, ईश्वरप्राप्त्यर्थं बहवः मार्गाः सन्ति। तेषु एकः प्रचलितः मार्गः अस्ति यत् यदि कोऽपि पुरुषार्थचतुष्टयानाम् अनुसरणं सम्यक्तया करोति सः प्राप्तिकर्तुं शक्नोति। अस्माकं यः ऐतिहासिकग्रन्थः वर्तते महाभारतम् इति, तत्र व्यासेन उक्तमस्ति धर्मे च अर्थे च कामे च मोक्षे च भरतर्षभ यदि हास्ति तदन्यत्र यन्ने हास्ति न तत्क्वचित्। अर्थात धर्म अर्थ काम मोक्ष इत्यादीनां सर्वेषामपि पुरुषार्थ चतुष्टयानां सर्वमपि यत्किमपि अस्ति तत्सर्वं महाभारते उक्तमस्ति। यत् अत्र अस्ति अर्थात महाभारते अस्ति तत्र तदेव अन्यत्र अस्ति। यत् महाभारते नास्ति तत् कुत्रापि अन्यत्र न दृश्यते इति स्पष्टमस्ति यत् पुरुषार्थचतुष्टयानां विषये महाभारते सर्वम् उक्तमस्ति। अस्माकं महाभारतं संस्कृते अस्ति। तर्हि यदि वयं पुरुषार्थचतुष्टयं ज्ञातुम् इच्छामः तर्हि अस्माकं संस्कृतस्य ज्ञानं परमम् आवश्यकं वर्तते। अपि च संस्कृतं पठित्वा अस्माकं मार्गः बहु किमपि सुलभः अपि भवति। व्यासः इतोपि उक्तवान् आसीत् यत् भारते तत् भारत, यन्न भारते तन्न भारत। यद् भारत अर्थात महाभारते अस्ति तत् अस्माकं विश्वे अस्ति। सः न केवलं पुरुषार्थचतुष्टयानां वदन् अस्ति अपि तु सः सर्वेषामपि विषयाणां विषये वदन् अस्ति यत् वयं जगति यत्किमपि पश्यामः तत् सर्वमपि महाभारते दृश्यते। एकस्मिन्नेव ग्रन्थे अस्माकं नीतिशास्त्रम्, अस्माकं ज्योतिषशास्त्रम्, अस्माकं शस्त्रविज्ञानम्, अस्माकं यत्किमपि विज्ञानं वर्तते तत् सर्वम् एकस्मिन्नेव ग्रन्थे वर्तते। तदपि सः अस्मान् बोधयति। इदानीम् अहम् एकम् इतोपि वक्तुमिच्छामि। जनाः वदन्ति यत् अस्माकं संस्कृतभाषा मृतभाषा अस्ति। नास्ति एषा मृतभाषा, यतोहि एषा भाषा सर्वासु भाषासु जीविता अस्ति। यतोहि संस्कृतभाषायाः बहवः शब्दाः बहुषु भाषासु वर्तन्ते एव। यदि सर्वेभ्यः अपि भाषाभ्यः संस्कृतशब्दाः निष्कासिताः भवन्ति चेत् सर्वाः भाषाः अपङ्गाः भविष्यन्ति। ते स्वजीवनमपि चालयितुं न सक्षमाः भविष्यन्ति। अस्मिन् विषये वयम् इतोपि पश्यामः यत् बहवः देशाः परस्परं कलहं कुर्वन्ति, परस्परं तत्र क्लेशः वर्तते। जनाः मानसिकीं किमस्ति समस्याम् अनुभवन्ति। तत्र अस्माकं संस्कृतं बहु सम्यक् उपदेशं ददाति। यतोहि अस्माकं संस्कृते अस्माकं ग्रन्थाः अस्मान् बोधयन्ति वसुधैव कुटुम्बकम्। अस्माकं वसुधा एव कुटुम्बकं वर्तते। अस्माकं ग्रन्थेषु इतोपि उक्तमस्ति अयं निजः परो वेति गणना लघुचेतसां सर्वे भवन्तु सुखिनः। एतादृश्यः भावनाः अस्माकं संस्कृतग्रन्थेषु वर्तते। अस्माकं संस्कृते यदा संस्कृतम् आसीत् तदा अस्माकं तादृशाः जनाः अभवन् ये विश्वस्य नेतृत्वं कृतवन्तः। अस्माकं संस्कृतस्य ज्ञानं यदा अस्माकं देशे प्रभूतं जीवितम् आसीत् तदा अस्माकं स्वामी विवेकानन्द, दयानन्द सरस्वती तादृशाः जनाः अस्माकं देशे अभवन्, ये विश्वस्य मार्गदर्शनं कृतवन्तः, ये विश्वम् अग्रे नीतवन्तः। तर्हि यदि अस्माकं देशे संस्कृतं पुनः भविष्यति निश्चयेन अस्माकं देशः विश्वगुरुः भवितुं शक्ष्यति एव। अपि च अस्माकं आराधना या भवेत् सा आराधना अस्माकं संस्कृतस्य आराधना एव भवतु इति अस्माकं लक्ष्यं भवतु इति वयं चिन्तयेम। यदि ईशवन्दनां वयं कर्तुम् इच्छामः तर्हि संस्कृतवन्दना एव ईशवन्दना अस्माकं भवतु। ईशवन्दना अस्माकं संस्कृतवन्दना, ईशाराधना अस्माकं संस्कृताराधना। अस्माकं संस्कृतम् एव अस्माकं ब्रह्म, अस्माकं संस्कृतम् एव अस्माकं विष्णुः,
संस्कृतम् एव रुद्रः भवति। यदि वयं भारतीयाः अस्माकं संस्कृतस्य विषये तादृशं चिन्तयिष्यामः, निश्चयेन अस्माकं संस्कृतम् अस्माकं जीवनेषु भविष्यति, अस्माकं जीवनेषु भविष्यति, अपि च अस्माकं किमस्ति प्रगत्यां भविष्यति, अस्माकं प्रगतिः भविष्यति संस्कृते। अनेन एव अहं स्ववाणीं विरमामि, यत् वयं सर्वे मिलित्वा न केवलं संस्कृतं पठेम, अपि च पठित्वा अन्यान् अपि पाठयेम। पाठयित्वा अस्माकं किमस्ति ज्ञानस्य वृद्धिः अपि भवति, अन्यः अपि जानाति। यदि वयम् एकं श्लोकं जानीमः संस्कृतस्य, तत् श्लोकं वयं पाठयामः। यदि वयम् एकं वाक्यं जानीमः, तत् वाक्यं पाठयामः। यदि वयम् एकं शब्दं जानीमः, तत् शब्दं वयम् अन्यान् बोधयामः। एषः अस्माकं लक्ष्यं भवतु इति अस्माकं विचारः भवतु। एतेन अहं स्ववाणीं विरमामि। जयतु संस्कृतं, जयतु भारतम्। जयतु संस्कृतं, जयतु भारतं। बहु शोभनं मुकेश महोदयः। यदि एतादृशाः नवयुवकाः, किशोराः संस्कृतसेवायां संलग्नाः भविष्यन्ति, संस्कृतस्य प्रचारार्थं प्रसारार्थं सन्नद्धाः भविष्यन्ति, तर्हि अवश्यमेव अस्माकं संस्कृतभाषा, अस्माकं प्राचीनं, तस्याः प्राचीनं गौरवम् अवश्यमेव प्राप्तुं समर्था भविष्यति। इदानीम् अग्रिमकार्यक्रमे अहम् आमन्त्रयामि सुश्रीः पूजा राउत भगिनीम्। कथ्यते यत् सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। सर्वेषाम् उपनिषदां सारः श्रीमद्भगवद्गीतासु एव निहितः। अस्माकं समूहे बहवः गीताव्रतिनः बन्धु भगिन्यः सन्ति, यान् सर्वा भगवद्गीता कंठस्था अस्ति। अहं तान् सर्वान् नमामि। तथैव तेषु एव एका भगिनी अस्ति, सुश्री पूजा राउत भगिनी। इदानीं तानेव श्लोकान् प्रस्तौति, यान् गीत्वा कुरुक्षेत्रे विश्वरूपदर्शनानन्तरं प्रबुद्धः अर्जुनः योगेश्वरं प्रति क्षमायाचनां कृतवान्। सखेति मत्वा प्रसभं यदुक्तं, हे कृष्ण हे यादव हे सखेति। तर्हि प्रस्तुता अस्ति सुश्री पूजा राउत भगिनी। सखेति मत्वा प्रसभं यदुक्तं, हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदं, मया प्रमादात् प्रणयेन वापि। यच्चावहासार्थमसत्कृतोऽसि, विहारशय्यासनभोजनेषु। एकोऽथवाप्यच्युत तत्समक्षं, तक्षामये त्वामहमप्रमेयम्। पितासि लोकस्य चराचरस्य, त्वमस्य पूज्यश्च गुरुर्गरीयान्। न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो, लोकत्रयेऽप्यप्रतिमः प्रभाव। तस्मात् प्रणम्य प्रणिधाय प्रसादये त्वामहमीशमीड्यम्। पितेव पुत्रस्य सखेव सख्यौ, प्रियः प्रियायार्हसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा, भयेन च प्रव्यथितं मनो मे। तदेव मे दर्शय देवरूपम्, प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। बहु शोभनं भगिनी। रणाङ्गणे अर्जुनं युद्धाय प्रेरयितुं
श्रीकृष्णः यदा विविधमार्गैः प्रयतमानः आसीत् तदा अर्जुनः विश्वरूपदर्शनस्य इच्छां प्रादर्शयत्। तदैव श्रीपरमात्मा तं विश्वरूपदर्शनं कारितवान्। तत्प्रसङ्गे एव स्वमनोगतं प्रकटयितुम् अर्जुनः यदुवाच तदेव पञ्चश्लोकात्मकं मनोगतं त्वया अत्यन्तशोभनतया प्रस्तुतं। धन्यवादः। इदानीं संस्कृतस्य महत्त्वस्य विषये वक्तुम् अहम् अजिता महोदयां निवेदयामि यत् सा अत्र संस्कृतस्य विषये किञ्चित् वदतु। स्वागतमस्ति महोदयायाः। सर्वेभ्यो नमो नमः। नमो नमः। नमो नमः महोदय। संस्कृत भाषा देवभाषा इति कथ्यते। एषा हि सूरभारती देववाणी इति कथ्यते। इयं भाषा पूर्णतः वैज्ञानिक भाषा अस्ति। अस्याः भाषायाः शब्दभण्डारः अति विपुलः अस्ति। विश्वस्य प्राचीनतमा भाषा इयमेव अस्ति। संस्कृतस्य अध्ययनेन वयं संस्कारिताः भवामः। अस्माकं भारतीयसंस्कृत्याः षोडश अस्यामेव संस्कारः अपि अस्ति। गीता पुराण वेदाः उपनिषदाः अस्यामेव अस्ति। संस्कृत भाषा सरला मधुरा जनप्रिया च अस्ति। जयतु संस्कृतं जयतु भारतं। सर्वेभ्यो नमो नमः। बहु शोभनम् अजिता भगिनी। इदानीं समयः अस्ति अस्माकं अतिथिमहोदयस्य उद्बोधनस्य, परन्तु अस्माकं मध्ये एका भगिनी अस्ति, व्यवसायेन तु या अभियन्ता अस्ति, तस्याः मनसि संस्कृतस्य अति अनुरागः अस्ति, अत एव संस्कृतम् अपि पठति सा। तथैव सा ओडिसी नृत्याङ्गना अपि अस्ति। भवन्तः सर्वे जानन्ति एव यत् महाकवि जयदेवकृत गीत गोविन्दं संस्कृत वाङ्मयस्य अत्यंत मधुरा अप्रतिमा च रचना। तस्याः एव रचनायाः अष्टपदीम् आधृत्य एषा भगिनी, यस्याः नाम सुश्रीः शुभदा मुजुमदारः अस्ति, भवतां समक्षम् एकाम् ओडिसी नृत्य प्रस्तुतिं प्रस्तौति। सखी हे केशी मथनम उदारम। नमस्कारः, नमो नमः। आज मैं आपके सामने एक अभिनय प्रस्तुत कर रही हूँ। इस अभिनय के प्रमुख पात्र हैं श्री कृष्ण, श्री राधा और राधा की सखी। इस अभिनय में राधा श्री कृष्ण के साथ बिताए हुए क्षणों को याद करने में लीन है। वह अपनी सखी से कहती है, हे सखी, केशी नामक दैत्य का वध करने वाले श्री कृष्ण से मेरा संगम करा दो। श्री कृष्ण ने सर्वप्रथम मेरे साथ रमण कर रति सुख का अनुभव किया था। उनके विरह में मेरा चित्त व्याकुल हो रहा है। इसलिए हे सखी, मनोरथ के प्रदाता श्री कृष्ण का मुझसे मिलन कराओ।
बहु बहु धन्यवादाः शुभदे भगिनी। भवती अत्यन्तमनोरमां मनोहरां रम्यां च नृत्यप्रस्तुतिं दत्तवती। इदानीं समयः अस्ति अस्माकं मुख्यातिथिमहोदयस्य उद्बोधनस्य। परन्तु तिष्ठन्तु किञ्चित् कालार्थं। वयं महोदयानाम् एतत् उद्बोधनं विश्वसंस्कृतदिवसस्य अस्य कार्यक्रमस्य रेकॉर्डिंग पार्ट 3 मध्ये श्रोष्यामः। तदा प्रभृति नमस्कारः, पुनर्मिलामः अग्रिमे रेकॉर्डिंग पार्ट 3 मध्ये। जयतु संस्कृतं, जयतु भारतम्।